गुरुभ्यो नमो गुरुभ्यः सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढा धीयताम् शान्त्यादिः परिचीयतां दृढतरं कर्माशु सन्त्यज्यताम् सद्विद्वानुपसृप्यतां प्रतिदिनं तत्पादुका सेव्यताम् ब्रह्मैकाक्षरमर्थ्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम् ब्रह्मैकाक्षरमर्थ्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम्। एतस्मिन् द्वितीये श्लोके मुख्यतः ये विद्वांसः सन्ति वेदान्तिनः आत्मनिष्ठावन्तः जनाः तेषां संगः प्राप्तव्यः, मध्ये मध्ये तैः सह उपवेष्टव्यं, तेषां विचारः श्रोतव्यः। कुत्रचित् प्रवचनादिकं प्रचलति तत् प्रवचनं श्रोतव्यं। यदि केचन प्रश्नाः संशयाः भवन्ति तदा तैः सह तद्विषये विचारः करणीयः। एवं चेत् ईश्वरस्य विषये शास्त्राणि यत् वदन्ति तस्मिन् स्पष्टा काचित् कल्पना उत्पद्यते अस्माकं मनसि। अतः सत्सङ्गः इति एकः विषयः। पुनः सत्सङ्गेन भगवद्भक्तिः प्राप्यते। भगवद्भक्तिः किञ्चिन्मात्रेण प्राप्ता, तस्मात् सत्सङ्गः, सत्संगेन भगवद्भक्तिः इतोपि वर्धते। अतः भगवद्भक्तिः तदर्थम् अग्रिमसोपाने सूच्यते। पुनः भगवद्भक्तिं प्राप्य अस्माकम् इन्द्रियाणां बाहिर्मुख्यमस्ति, बहिर्मुखता अस्ति। इन्द्रियाणि अनावश्यकविषयाणां चिन्तनं कुर्वन्ति। अतः तद्विषये किंचित नियन्त्रणमपि आवश्यकं भवति। अतः शम दम इति एतत् उभयमपि सूच्यते। पुनः यदा विचारस्य काचित् परिपक्वता प्राप्यते तदा तदर्थम् अन्यानि सर्वाणि कार्याणि पार्श्वे संस्थाप्य केवलम् एकमेव कार्यं, एकमेव चिन्तनं, तदर्थं विविदिशा संन्यासः इति सूच्यते। संन्यासस्य प्रकारद्वयमपि अहम् अग्रे वदिष्यामि तस्मिन् समये। यदा मनसि विविदिशा संन्यासः अर्थात् वेत्तुम् इच्छा, ज्ञातुम् इच्छा। यदा आत्मानं ज्ञातुम् इच्छा भवति, परमात्मानं ज्ञातुम् इच्छा भवति, अर्थात् परमात्मचैतन्यं किमिति ज्ञातुम् इच्छा भवति, तदा तत्पूर्तये कश्चन विद्वान् द्रष्टव्यः। अतः तस्य समीपं गन्तव्यं। तस्य नामेव अस्ति गुरोः समीपगमनं, गुरूपसदनं।
एवं गुरुसमीपं गत्वा तस्य सेवा सत्कारः पूजा सः यथा प्रसन्नः भवेत् आचार्यः। अनन्तरं यदा आचार्यः गुरुः प्रसन्नः भवति तदा सर्वाः विद्याः उद्घाट्य पुरतः स्थापयति। अन्यथा सः पश्यति पुरतः विद्यमानस्य बहु अहङ्कारः अस्ति, एतस्य केवलं सामान्यचर्चा एव अस्ति, आत्मविद्यां ग्रहीतुं सामर्थ्यं नास्ति, अधिकारी नास्ति, यतः सः सामान्यम् उत्तरं दत्त्वा अनन्तरं विषयं त्यजति। परन्तु यदि अधिकारी अस्ति, उत्तरं श्रोतुं तस्य मानसिकता अस्ति, तर्हि तमेव विषयं सः सम्यक् बोधयति। अतः गुरुशुश्रूषा द्वारा सः प्रश्नं पृच्छति चेत् उत्तरं प्राप्नोति चेत् ततः श्रवणस्य आरम्भः भवति। एवम् एतस्मिन् श्लोके एते विषयाः, एतानि साधनानि अत्र सन्ति। अत्र इदानीं यत् साधनं निरूप्यते द्वितीयम् अस्ति भगवतो भक्तिर्दृढाधीयताम्। भगवतः विषये अर्थात ईश्वर विषये अस्माकं भक्तिः दृढ़ा भवेत्। भक्तिः दृढ़ा भवेत् इत्युक्ते भक्तिः अस्ति, भक्तौ इतोपि संवर्धनं भवति, इतोपि वर्धनं भवति। यदा भक्तौ वर्धनं भवति, भक्तिः दृढ़ा भवति, तदा तद्विषये अस्माकं कुतूहलद्वारा प्रश्नानां समाधानं यत् भवति तत् हृदये तिष्ठति, तस्य परिणामः भवति। अत्र एकः अंशः सदा सर्वदा स्मरणीयः। आध्यात्मिक यात्रायां आत्मसाक्षात्कार मार्गे वयं स्मः। आत्मसाक्षात्कारः इत्युक्ते आत्मनः वास्तविक स्वरूपस्य ज्ञानम्। इदानीम् आत्मनः ज्ञानं नास्ति इति नास्ति, ज्ञानं तु अस्ति, परन्तु वास्तविक स्वरूपं वयम् आत्मनः न अवगच्छामः। इदानीं देहमधिकृत्य अथवा इंद्रियाणि अधिकृत्य अथवा मनः बुद्धिः एतान् सर्वान् अंशान् अधिकृत्य वयं स्वस्य परिचयम् अवगच्छामः। अतः अहं बुद्धिमान् अस्मि उत मंदबुद्धिः इति बुद्धिमधिकृत्य, अहम् अशान्तः अस्मि मनः अधिकृत्य, एवमेव अहं बधिरः अस्मि काणः अस्मि, अस्माकं चक्षुरिन्द्रिय श्रोत्रेन्द्रिय इत्यादिकं सर्वम् अधिकृत्य, मम हस्तौ कार्यं कुरुतः न कुरुतः, पादेन खञ्जः अस्मि, कर्मेन्द्रियम् अधिकृत्य, अहम् उन्नतः गौरः कृष्णः देहमधिकृत्य, एते सर्वेपि परिचयाः अस्माकं देहादिकम् अधिकृत्य सन्ति। वास्तविक परिचये आत्मनि एते अंशाः न सन्ति। एतेषाम् अंशानां तु आवागमनमस्ति। मुख्यः अंशः तु आत्मा, सः तु अशरीरी अस्ति। आत्मनः मृत्युः नास्ति, आत्मनः जन्म नास्ति।
आत्मा निर्गुणः अस्ति, निराकारः अस्ति, अविक्रियः अस्ति, शास्त्राणि वदन्ति, वेदाः वदन्ति, वास्तविकस्थितिः अस्ति। सः अस्माकं स्वरूपः, तत्स्वरूपम् अवगन्तुम् अस्माकम् एषा यात्रा अस्ति। परन्तु इन्द्रियाणां विषयः आत्मा नास्ति, अतः सहजतया वयम् अवगन्तुं न शक्नुमः। एतदर्थं प्रथमं सोपानं भवति सगुणस्वरूपं ज्ञातव्यम्। ईश्वरस्य निर्गुण निराकार रूपम् अस्ति इति वयं जानीमः, परन्तु ईश्वरस्य निर्गुण निराकार रूपस्य दर्शनं वयं कर्तुं न शक्नुमः, अवगन्तुं शक्नुमः। अनुभवः अपि बुद्धिद्वारा मनसा वा इन्द्रियादिभिः न शक्यते। अनुभवः अपि साक्षात् साक्षी द्वारा एव शक्यते। अतः साक्षी भाष्यमेव। यथा मनसः सुख दुःखमपि इन्द्रियादि द्वारा नावगम्यते, साक्षी भाष्यमस्ति, तथैव आत्मनः स्वरूपम् आत्मद्वारा एव अवगन्तुं शक्यते। आत्मैव ह्यात्मना ज्ञायते आत्मानं। परन्तु तस्मात् पूर्वं यदि सगुण साकार स्वरूपम् अवगच्छामः तर्हि निर्गुण निराकार स्वरूपम् अवगन्तुं सरलता भवति। अतः ईश्वरस्य सगुण साकार स्वरूपम् अवगन्तव्यं भवति। ईश्वरस्य सगुण साकार स्वरूपं यदा अवगच्छामः तदा अस्माकम् ईश्वरं प्रति श्रद्धा भक्तिः इतोपि वर्धते। यथा कस्यचित् जनस्य विषये कोऽपि वदति, सः बहु सज्जनः अस्ति, बहु उत्तमः अस्ति, बहु उत्तमं कार्यं करोति। उदाहरणं यथा इदानीं प्रकृतम् उदाहरणं पश्यामः। सामान्यं यथा नरेन्द्र मोदी अस्ति, तस्य विषये बहूनाम् अभिप्रायः बहु उत्तमः अस्ति, परन्तु यदा सः प्रत्यक्षं नरेन्द्र मोदी महोदयं सः पश्यति, उपविशति, वार्तालापं करोति, तदा तस्य तस्मिन् श्रद्धा इतोपि वर्धते। जनाः तद्विषये बहु बहु किमपि उक्तवन्तः भवन्ति, कदाचित् प्रशंसावचनानि, कदाचित् निन्दावचनानि, परन्तु यदा प्रत्यक्षं तेन सह कोऽपि कार्यं करोति, तस्य भावनाः पश्यति, तदा इतोपि श्रद्धा वर्धते। तथैव ईश्वरविषये वयं सामान्यं किञ्चित् जानीमः, परन्तु इतोपि अधिकं यदा जानीमः तदा अस्माकं श्रद्धा इतोपि वर्धते। सा एव श्रद्धा भक्तिरूपेण परिणता भवति। सा एव भक्तिः अस्माकम् ईश्वरसामीप्यं प्रापयति अस्मान्। अतः ईश्वरस्य विषये यदा ईश्वरः एव ईश्वरः परमात्मा इति यदा वदामः, तदा जीवात्मा परमात्मा इति रूपेण यदा पश्यामः, तदा जीवात्मा अहं, परमात्मा ईश्वरः। अतः ईश्वरः यदा अस्माकम् एव परम आत्मा अस्ति, ईश्वरोऽपि वदति मम एव अंशाः सर्वे जीवाः सन्ति, ममैवांशो जीवलोके जीवभूतः सनातनः इति भगवान् श्रीकृष्णः स्पष्टं वदति भगवद्गीतायां। तथैव सर्वत्र अणुमात्रं यदि ईश्वरः एव अस्ति तर्हि ईश्वरं विहाय अन्यः नास्ति, तर्हि मयि ईश्वरं विहाय अन्यः कः आत्मा भवितुमर्हति? एवं तात्विकदृष्ट्यापि चिन्तयामः, तदा स्पष्टतया एतद् अवगम्यते। अतः ईश्वरं यदा वयं शास्त्रद्वारा अवगच्छामः तदा ईश्वरद्वारा एव, ईश्वर अवगमनद्वारा एव ईश्वरस्य सर्वव्यापकताम् इत्यादिकम् अवगत्य
अहम तस्मात् पृथक् नास्मि इति बोधः अपि भवति। एवं आत्मा अनात्मा इत्यनयोः विवेकः यदा जायते तदा अस्माकं स्पष्टतया साक्षात्कारं प्रति अस्माकं गतिः भवति। अग्रे वयं वर्धनं कुर्मः। अतः अत्र एकं प्रथमं वाक्यं यत् स्थापितमस्ति बहु महत्त्वपूर्णमस्ति। कठोपनिषदः मन्त्रः अस्ति, नायमात्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन यमे वैष वृणुते तेन लभ्यस्तस्यैष आत्मा विवृणुते तनुं स्वाम्। अयमात्मा प्रवचनेन न लभ्यः अर्थात बहुभाषणं शृणोति अथवा बहुभाषणं करोति आत्मनः विषये, तेन भाषणमात्रेण, भाषणश्रवणमात्रेण अथवा भाषणेन केवलम् आत्मनः स्वरूपम् अवगन्तुं न शक्यते। आत्मनः स्वरूपम् अवगन्तुम् अंतःकरणस्य शुद्धिः आवश्यकी भवति। यदि भाषणम् अस्माकं कामना प्रेरितम् अस्ति, यशप्राप्तये अस्ति, लोकेशना अस्ति, तदा हृदये शुद्धिः नास्ति। यदि हृदये शुद्धिः नास्ति तर्हि भाषणं वयं सम्यक् कर्तुं शक्नुमः, तत्र सन्देहः नास्ति। परम् आत्मनः स्वरूपस्य प्रकटनं तत्र न भवति। यतः आत्मस्वरूपं तदा एव प्रकटितं भवति यदा तस्य उपरि एकमपि आवरणं न भवति। सर्वाणि आवरणानि यदा निर्गच्छन्ति तदा एव स्वरूपस्य प्रकटनं भवति। अतः अयमात्मा प्रवचनेन न लभ्यः इति यमराजः नचिकेतसः पुरतः वदति। न मेधया, बहुबुद्धिः अस्ति चेत् महान् साइंटिस्ट भवितुमर्हति, परन्तु महान् साइंटिस्ट अस्ति आत्मसाक्षात्कारः शक्यते इति नास्ति। यतः आत्मसाक्षात्कारार्थम् आवश्यकगुणाः सन्ति। एवं चेत् बहु मेधया अपि न लभ्यते, न बहुना श्रुतेन अपि। तर्हि कथं लभ्यते? एष आत्मा यं वृत्ते, आत्मा यस्य वर्णनं करोति। वयम् आत्मानं वर्णनं कुर्मः इति न, वयं कुर्मः, आत्मनो वर्णनं कुर्मः। आत्मा अपि यदा अस्माकं वर्णनं करोति तदा लभ्यते। इत्युक्ते एकेन हस्तेन यथा ताली प्रदानं न शक्यं तथा केवलं मम कथनेन मम आत्मा न सम्भवति। मम आत्मसाक्षात्कारार्थं मम यत् अहम् इति स्वरूपम् अस्ति तत् स्वरूपम् अन्य स्वरूपं त्यक्त्वा यदा भवति तस्य अर्थः स्पष्टः अस्ति। यावत् कालपर्यन्तम् अन्यान् विषयान् त्यक्तुं सिद्धः नास्मि तावत् कालपर्यन्तम् अहं स्वयं आत्मनः स्वरूपम् अवगन्तुं न शक्नोमि। अतः भिन्नरीत्या भगवान् यमराजः आचार्यः वदति, यम् एषः आत्मा यं वृणुते तेन लभ्यः। तेन लभ्यः इत्युक्ते कथं लभ्यः? यथा वस्तु लभ्यते, यथा वयम् आपणात् वस्तूनि आनयामः तथा लभ्यते, तथा न। विवृणुते, अयमात्मा स्वां तनूं विवृणुते, स्वस्य स्वरूपं प्रकटयति। प्रकटनम् एव स्वरूपस्य ज्ञानमस्ति, बोधः अस्ति। स्वस्य स्वरूपस्य बोधः एव स्वस्य स्वरूपस्य साक्षात्कारः अस्ति।
अतः उच्यते आत्मसाक्षात्कारः इति। एतदस्माकं टार्गेट् अस्ति। आत्मसाक्षात्कारः अस्माकं टार्गेट्। वेदान्तिनाम् आध्यात्मिक जीवन जीवितुं ये इच्छन्ति तेषां मोक्षं प्राप्तुं ये इच्छन्ति तेषाम्। अतः टार्गेट् निमित्तं ये अन्येपि बहवः स्टॉपेज सन्ति, तेषामपि आवश्यकता भवति। अतः ईश्वरानुग्रहः आवश्यकः भवति। ईश्वरस्य कृपा, गुरोः कृपा इत्युक्ते शास्त्रकृपा, अनन्तरम् आत्मकृपा। एतत् भवति। ईश्वरस्य कृपा सर्वदा अस्ति, सर्वत्र अस्ति, सर्वेषां कृते अस्ति। तत्र समानतया अस्ति। गुरोः कृपा तदा भवति यदा शास्त्रं प्रति अस्माकं दृढ़ श्रद्धा भवति। पठितुम्, आलोडनं कर्तुं, चिन्तनं कर्तुं, तद्विषये दिनं दिनद्वयं दिनत्रयमपि कदाचित् चिन्तनपेक्षितं भवति। यथा तस्य चिन्तनम् अग्रे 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 कुर्वन्तः गच्छामः तथा तस्य रूपं प्रकटितं भवति। वास्तविकं रूपं यदा प्रकटितं भवति तदेव शास्ति। अतः गुरुः अपि पश्यति एषः चिन्तनं कुर्वन् अस्ति, कुत्रचित् समस्या अस्ति चेत् गुणं करोति। अतः गुरोः कृपा अपि आवश्यकी। गुरोः कृपा तदेव शास्त्रकृपा अस्ति, ईश्वरस्य कृपा अस्ति, गुरुः कृपा अपि अस्ति। परन्तु आत्मकृपा यदि नास्ति, अहं स्वयमेव यदि सिद्धः नास्मि तदानीमपि सिद्धिः नास्ति। अतः आत्मकृपा अपि आवश्यकी भवति। सर्वविध सुविधाः सन्ति, परन्तु अहम् अग्रे गन्तुं यदि सिद्धः नास्मि, लक्ष्यं प्रति गन्तुं कथमपि न शक्यते। अतः लक्ष्यं प्रति गन्तुं ईश्वरस्य कृपा, शास्त्रकृपा, गुरोः कृपा, आत्मकृपा अपि आवश्यकी भवति। एवं ईश्वरानुग्रहः सर्वेभ्यः समानरूपेण लभ्यते। परं येन मनसा बुद्ध्या हृदयेन सः ईश्वरः इह्यते तेन सामीप्यम् अनुभूयते। अतः ईश्व्यं तदा एव अनुभूयते यदा अस्माकं मनः बुद्धिः हृदयं सर्वमपि ईश्वरं प्रति समर्पितं भवति। एतस्य नामेव अस्ति अव्यभिचारिणी भक्ति। अर्थात मम हृदये ईश्वरं विहाय अन्यस्य कस्यापि प्रवेशः नास्ति। प्रवेशः अस्ति चेत् व्यभिचारी। व्यभिचारः अर्थात विचारे परिवर्तनं भवति, अन्येषां समावेशः, तस्य नामेव अस्ति व्यभिचारः। अव्यभिचारः इत्युक्ते अन्यत्र कुत्रापि विचरणं नास्ति, अन्यत्र गमनं नास्ति, अन्येषां प्रवेशः नास्ति, केवलम् ईश्वरस्य एव ईश्वराय एव तत्र मार्गः। अतः तस्मिन् हृदये यदा ईश्वरः एव सर्वदा तिष्ठति तदा सा एव भक्तिः अव्यभिचारिणी भक्तिः भवति। अव्यभिचारिणी भक्तिः अपि दृढा भवति। व्यवहारे पश्यतु, वयं व्यवहारे अस्माकं सम्बन्धः कीदृशः भवति। अस्माकं उदाहरणं यथा पुत्रस्य पितृभक्तिः अस्ति, पुत्रस्य मातृभक्तिः अस्ति, एवं बहूनां पत्नीभक्तिः अपि भवति, पतिभक्तिरपि भवति, अपेक्षिता अपि। तत्र अयोग्यं किमपि नास्ति। परन्तु यदा पुत्रस्य पितृभक्ति, तदा पिता जनकः, माता जननी, अतः जनक जन्य भाव संबंधः भवति पित्रा सह, जननी जन्य भाव संबंधः भवति मात्रा सह। एवमेव सर्वैः सह तस्य संबंधः। परन्तु ईश्वरं प्रति यदि कस्यापि संबंधः अस्ति
तर्हि केवलं भक्तिसम्बन्धः एव अस्ति। उदाहरणं यथा बहवः बालगोपालं पूजयन्ति, बालकृष्णं पूजयन्ति, केचन ईश्वरं पुत्रः इति मत्वा पूजयन्ति, केचन अथवा काश्चन ईश्वरः पतिः इति मत्वा पूजयन्ति, केचन मत्वा सखी इति मत्वा, यथा द्रौपदी सखी इति मत्वा पूजयन्ति। सर्वेषां मनसि पुत्रभाव, मित्रभावना, पतिभावना अथवा शत्रुभावना अपि भवितुमर्हति। केचन ईश्वरं शत्रुरूपेण पूजयन्ति, सर्वदा तस्य स्वप्नं पश्यन्ति, जागं कृत्वा तस्य नामेव स्मरणं भवति, सर्वदा तस्य नामेव स्मर्यते, शत्रुरूपेण अपि स्मरणं भवति, अतः शत्रुरूपेण अपि भक्तिः अस्ति। एवं चेत् भिन्न भिन्न रूपेण भक्तिः अस्ति, परन्तु सर्वेषां मध्ये यथा जन्यजनक भावः, जननी जनक भावः अथवा सख्य भावः इति सह भावः नास्ति, भावः तु एकः एव अस्ति, भक्तिः। अतः ईश्वरेण सह व्यवहारेषु यदा वयं भिन्न भिन्न सम्बन्धं पश्यामः, तेषां परिवर्तनं वयं पश्यामः। कदाचित् बाल्यकाले एकस्मिन् विद्यालये एकः बालः एका बालिका द्वौ अपि पठतः, तदानीं सहपाठी, अनन्तरं किञ्चित् कालं गत्वा सखीभावः, मित्रभावः, किञ्चित् कालं गत्वा विवाहः भवति, तदा पतिभावः, पत्नीभावः, भावपरिवर्तनमस्ति, परन्तु ईश्वरेण सह तु एकः एव भावः भवति, केवलं भक्तिभावः। अतः ईश्वरेण सह अन्यत् सम्बन्धं किमपि वयं न पश्यामः, न अपेक्षितं, तथा नास्ति अपि। एकः एव भावः भवति, मातृत्वं पुत्रत्वं या कापि दृष्टिः, परन्तु तत्र एकः एव भावः भवति। ईश्वरः अपि तथैति, ये जन्ते तांस्तथैव भजाम्यहम्। अर्थात् किमर्थं कश्चन पुत्रभावः, कश्चन पतिभावः, मम एकमेव कार्यं, कोऽपि पत्नी वदतु, कोऽपि पुत्रः वदतु, अतः सर्वेषां कृते अहं पुत्रः, पत्नी, पतिति भवामि। ईश्वरः तथा न चिन्तयति। ईश्वरः वदति, अस्तु, येन रूपेण यथा माम् आह्वयन्ति, पश्यन्ति, भजन्ति, अहं सर्वेषां तथा स्वीकारं करोमि। ईश्वरोऽपि तथा। पश्यतु, अत्र एकं बहु उत्तमम् उदाहरणमस्ति। स्वामी दयानन्दः, अस्माकं गुरुवर्याः, बहुवारं वदन्ति स्म कि जीवने स्थितिः कथं भवति। तत्र एकः आसीत्, स्वामिनः गुरुमहाराजानां सेवां करोति स्म, परं तस्य कण्ठः बहु उत्तमः आसीत्। सः सम्यक् भजनानि गायति स्म। मध्ये मध्ये तम् आहूय स्वामी दयानन्द महाराजाः बहु सङ्गीतप्रियाः, अतः किमपि गायतु, तस्य समीपतः भजनं शृणोति स्म। सः पाचकः, प्रातः मध्याह्ने सायं सदा सदा पाककार्यं करोति स्म, परन्तु मध्ये मध्ये पाकशालायां किञ्चित् गीतम् अपि गायति स्म। तदा स्वामिनः मनसि आगतं, यदि एषः किञ्चित् प्रशिक्षणं तर्हि उत्तमः गायकः भवितुम् अर्हति। अतः तस्य एड्मिशन् संस्कृतविद्यालये कृतवान्। सम्यक् मार्गदर्शनं प्राप्य उत्तमः गायकः अभवत्। अनन्तरं स्टेज प्रोग्राम तं सर्वं गायति। पूर्वं केवलं पाककार्यमासीत्, कदाचित् अर्थात् फुल टाइम पाककार्यं, कदाचित् किञ्चित् टाइम तस्य
गीतगानम् इदानीं फुल टाइम गीतगानं कदाचित् पाककार्यम् एकवारं सः स्वामिनः दर्शनाय आगच्छति गुरुमहाराजानां दर्शनाय किमपि निर्मातव्यमासीत् रात्रौ स्थितवान् प्रातः सः अल्पाहारं निर्माय दत्तवान् तदा स्वामिनः पृष्टवन्तः भवान् पाककार्यम् अपि स्मरति किल सः उक्तवान् बहु समयः किमपि न भवति एतत् कार्यं कर्तुं परन्तु इतोपि कदाचित् मध्ये गच्छामि अर्थः कः अभवत् पूर्वं पूर्णावधि पाचक आसीत् अनन्तरं पूर्णावधि पाचकः आसीत् अल्पावधि गायकः परिवर्तनं प्राप्य पूर्णावधि गायकः अभवत् अल्पावधि पाचकः अस्माकं जीवने एतत् द्रष्टव्यम् एतद् आवश्यकं भवति अर्थात् प्रासंगिक भक्तित्वात् पूर्णावधि भक्तित्वं यथा तस्य पाचकस्य पूर्णावधि पाचकत्वम् आसीत् प्रासंगिक संगीतत्वम् आसीत् तस्मात् सः पूर्णावधि संगीतत्वं प्राप्तवान् प्रासंगिक पाचकत्वम् एवं अस्माकं जीवने पूर्णावधि व्यवहारकत्वम् इदानीम् अस्ति प्रायः 24 घण्टासु अस्माकं 900 कालः व्यावहारिक कार्येषु गच्छति अन्यानि कार्याणि कुर्मः तत्र यदि परिवर्तनम् आनयामः 99% व्यावहारिक कार्यं यदस्ति तत् त्यक्त्वा यदि वयं 99% अस्माकं ईश्वरचिन्तनम् आत्मचिन्तनम् आध्यात्मिक कार्यम् आनयामः तर्हि अस्माकं जीवनं परिवर्तितं भवति पूर्णावधि व्यवहारकत्वात् प्रासंगिक व्यवहारकत्वं यदस्ति तत्र परिवर्तनं कुर्मः पूर्णावधि व्यवहारस्य स्थाने पूर्णावधि भक्तित्वम् आनयामः अनन्तरं व्यवहारं प्रासंगिकं कर्तुं शक्नुमः एवं यदि कृतं तर्हि अस्माकं जीवने अस्माकम् एषा भक्तिः दृढत्वं प्राप्नोति अन्यदपि रमण महर्षिः अन्य आचार्याः अपि वदन्ति भक्तिः अपि त्रिधा अस्ति एकं तु काया शरीरेण कायया द्वितीयं वाचा तृतीयं मनसा कायया किमस्ति जपः पूजनमस्ति पूजादिकार्यं कायया अस्ति जपकार्यं वाचा अस्ति वागेन्द्रिय उपयोगः अस्ति चिन्तनकार्यं मनसा अस्ति अतः उत्तरोत्तरं शरीरद्वारा यानि कर्माणि सन्ति तानि कर्माणि यदि मनसा वाचा परिवर्त्यन्ते तदानीम् उत्तमतां प्राप्नुवन्ति शरीरापेक्षया इंद्रियादि द्वारा वागेन्द्रियादि द्वारा कृतं कार्यम् इतोपि उत्तमम् अस्ति तदपेक्षया मनसा मानसिक पूजा मानसिक जपः मानसिक कार्यम् इतोपि श्रेष्ठमस्ति अतः रमण महर्षिः वदति कायवाङ् मनः कार्यमुत्तमम् पूजनं जपश्चिन्तनं क्रमात् काय वांग मनः कार्यम् उत्तमम् कथं पूजनं काय कार्यं जपः वांग कार्यं चिन्तनं
मनः कार्यं मनसः कार्यम्, अतः क्रमशः एतानि यानि कार्याणि सन्ति, कायकार्यं, वाङ्कार्यं, मनकार्यं, क्रमशः पूजनं जपं चिन्तनम् इत्यादि श्रेष्ठत्वं प्राप्नोति। अतः शनैः शनैः अस्माभिः अस्माकं भक्ति कार्ये मानसिक भक्तिः वर्धनीया, मनसा कार्यं वर्धनीयम्। यतः मनः प्रधानमस्ति। एवं पश्यामः चेत् मानसिक पूजा बहु सरला अस्ति। कुत्रापि पुष्पाणि आनेतुं गन्तव्यं नास्ति। नेत्रे निमील्य कल्पनां करोतु, कमलपुष्पार्पणं करोमि, पाटलपुष्पम् अर्पयामि। विश्वस्य यानि उत्तमानि पुष्पाणि सन्ति, तस्य समयः अस्ति नास्ति, सीजन् अस्ति नास्ति, अर्पयितुं शक्यते, अर्पितुं शक्यते, वयम् अर्पयामः। श्रेष्ठतम पुनः तद् श्रेष्ठम् इत्यपि उच्यते। एवं एतेन क्रमेण निरन्तरम् ईश्वरं प्रति अस्माकं श्रद्धा वर्धनं भवेत्, अस्माकं भक्तिवर्धनं भवेत्। एतत् सर्वं सम्भवति गुरोः सानिध्यं प्राप्य। अतः सद्विद्वान् उपसृप्यतां यदा सत्संगः सत्सु विधीयतां यदा उक्तं, सज्जनानां यदा संगः भवति, भक्ति मार्गे आध्यात्मिक मार्गे ये सन्ति तेषां यदा संगः भवति, तेषां यदा मैत्री भवति, तदा तत्पठितुं प्राप्यते। यदि कश्चन मद्यपः अस्ति, मद्यपस्य मैत्री भवति, तर्हि सः मद्यं पातुं प्रेरयति। यदि कश्चन धूम्रपानं करोति, धूम्रपः अस्ति, तर्हि सः अस्माकं पुरतः धूम्र शलाकां स्थापयति, धूम्रं स्थापयति, तत् पातुं प्रेरयति। यस्य मनसि, यस्य शरीरेण, यस्य इन्द्रियाणां द्वारा यादृशं कार्यम् अस्ति, तदेव सः तत् कर्तुं प्रेरयति। अतः संगस्य प्रभावः एषः। ईश्वर यः यस्य संगं कुर्मः, सः आध्यात्मिक मार्गे अस्ति चेत् अस्माकम् आध्यात्मिक मार्गं प्रति उन्नतिः शीघ्रं भवति। एषा उन्नतिः एवं प्रकारेण भवति, सः एव अस्मान् बोधयितुं शक्नोति। कायद्वारा भक्तिः, इन्द्रियादिद्वारा भक्तिः अथवा मानसिक भक्तिः कथं क्रमेण प्राप्तव्यं सर्वं सः बोधयितुं शक्नोति, तत् प्राप्यते। ईश्वरं प्रति सततं यदा अस्माकं सभानता भवति, तदा अस्माकं भक्तिः दृढा इति वक्तुं शक्यते। अस्तु, ईश्वरः कः इति प्रश्नः चेत्, ऐश्वर्यस्य समग्रस्य वीर्यस्य यशसः श्रियः ज्ञानस्य च वैराग्यस्य षण्णां भग इतीरणा। तो भग यस्य समीपे अस्ति सः भगवान्। यस्य समीपे भग इत्युक्ते सम्पत्तिः। यथा धनमस्ति, ज्ञानमस्ति, ज्ञानवान्, विद्या अस्ति, विद्यावान्, तथैव भगः अर्थात संपत्तिः अस्ति, सः भगवान्। परन्तु संपत्तिः इत्युक्ते का? तो ऐश्वर्यस्य समग्रस्य, समग्रम् ऐश्वर्यं यस्य समीपे अस्ति, वीर्यस्य, वीर्यं तेजः, यशसः अर्थात यशः, श्रियः, ज्ञानस्य च वैराग्यस्य अर्थात ज्ञानमपि अस्ति, वैराग्यमपि यस्य समीपे अस्ति, एतदेव अस्ति भगः, संपत्तिः। एतत् षट् यस्य समीपे अस्ति, एतत् षट् केवलम् ईश्वरस्य समीपे भवितुम् अर्हति। समग्रम् ऐश्वर्यं, किंचित् ऐश्वर्यं मनुष्याणां देवानां समीपे भवितुम् अर्हति। मनुष्यस्य अपेक्षया देवस्य समीपे किंचित् अधिकं ऐश्वर्यं भवितुम् अर्हति। परन्तु समग्रम् ऐश्वर्यं तु केवलम् ईश्वरस्य समीपे एव सम्भवति। संपूर्ण शक्तिः मानवः शक्तिमान् भवितुम् अर्हति
देवः इतोपि शक्तिमान् भवितुमर्हति, परन्तु संपूर्ण शक्तिः सर्वशक्तिमान् तु ईश्वरः एव अस्ति। एवं सर्वेपि गुणाः, एते सर्वेपि गुणाः केवलम् ईश्वरस्य समीपे भवन्ति। अतः षड् सम्पत्तयः संपूर्णतः यस्य समीपे अस्ति सः एव भगवान्। अन्यदपि उत्पत्तिं च विनाशं च भूतानामागतिं गतिं वेत्ति विद्यामविद्यां च स वाच्यो भगवान् इति। सः एव भगवान् इति उच्यते। यः उत्पत्तिं जानाति, केषां? भूतानां, प्राणिनां। प्राणिनां उत्पत्तिं, समग्र सृष्टेः उत्पत्तिं जानाति, विनाशमपि जानाति, प्राणिनां जीवानां आगमनं गमनं आगति गति सर्वमपि जानाति, वेत्ति। समग्र विद्या अविद्या उभयमपि वेत्ति। सः भगवान् इति उच्यते, सः ईश्वरः इति उच्यते। अतः ईश्वरस्य एषा व्याख्या अस्ति। एषः ईश्वरः यदि मम अस्ति, एषः ईश्वरः यदि मया सह अस्ति, एतादृश ईश्वरे यदि मम अपारा श्रद्धा अस्ति, दृढ़ा भक्तिः अस्ति, तर्हि अहमपि ईश्वर संपन्नः, ईश्वरयुक्तः। ईश्वरस्य संपूर्ण शक्तिः मम शक्तिः अस्ति। ईश्वरस्य संपूर्णं बलं मम बलम् अस्ति, यतः मम पृष्ठतः ईश्वरस्य बलम् अस्ति। एवं ईश्वरस्य कृपा मम उपरि सदा सर्वदा अस्ति। यदा ईश्वरस्य कृपा सदा सर्वदा अस्ति, तदा ईश्वरः सदा सर्वदा हस्तं गृहीत्वा एव तिष्ठति। बहु उत्तमः एकः उत्तमं वर्णनमस्ति। रामकृष्ण परमहंसः वदति स्म, यथा एकः लघुबालः यदा भ्रमणार्थं गच्छति, तदा पिता अथवा ज्येष्ठः अग्रजः तेन सह गच्छति, माता वा। पिता एवं अंगुलिं दर्शयति, पुत्रः बालः अंगुलिं गृह्णाति, अनन्तरम् अंगुलिं गृहीत्वा गच्छति। यदा मार्गे कश्चन गर्तः आगच्छति, तदा बालकस्य हस्तः अंगुलितः निर्गच्छति। बालकः गर्ते पतितुं गच्छति, कदाचित् पतति अपि। रामकृष्ण जी वदति, एतस्य स्थाने किंचित् विपरीतं चिन्तयतु। यदि बालकस्य अंगुलिं ईश्वरः गृह्णाति, पूर्वं किम् आसीत्? ईश्वरस्य अंगुलिः बालेन गृहीता। इदानीं बालकस्य अंगुलिः ईश्वरेण गृहीता। ईश्वरः यदि बालकस्य अंगुलिं गृह्णाति, मार्गे यदि गर्तः आगच्छति, बालकः कथमपि न पतति, पतितुं न शक्नोति, यतः बालकस्य हस्तः कदाचित् मुक्तः भवति, परम् ईश्वरस्य हस्तः मुक्तः न भवति। ईश्वरः तं गृह्णाति, गृहीत्वा एव स्थापयति। एवं यदि अस्माकं स्थितिः अस्ति, ईश्वरः यदि अस्मान् गृहीत्वा तिष्ठति, तदा अस्माकं कदापि दूरवस्थितिः न भवति। एवं चेत् एतादृशी स्थितिः अस्ति चेत् अस्माकम् इच्छा अस्ति आत्मज्ञानम्। अतः आत्मज्ञानार्थम् ईश्वरः अस्माकं पुण्यानां कर्मणाम् अध्यक्षः ईश्वरः अस्ति। अस्माकं पुण्यकर्माणि, तादृशपुण्यकर्माणि एतस्मिन् मार्गे सः योजयति, ईश्वरस्य साहाय्यं प्राप्यते। अतः ईश्वरस्य साहाय्येन अस्माकं एषा यात्रा इतोपि सुचारुतया भवति। सः अग्रे इतोपि अनुकूलतां साधयति, उत्तम गुरुं प्रापयति, गुरुं प्रति नयति, ज्ञानवर्धनं करोति, बुद्धेः रक्षणं भवति, आरोग्यं सम्यक् तिष्ठति, सर्वविध सुविधा अस्ति। परन्तु शरीरं यदि निरोगं नास्ति, आरोग्यं सम्यक् नास्ति, तर्हि गुरुः अस्ति, ईश्वरस्य कृपा अस्ति, शास्त्रचिन्तनमपि प्राप्तुं शक्यते, परं शरीरमेव नास्ति चेत् किं कर्तुं शक्यते? अतः ईश्वरः सर्वं तत्र
स्थापयित्वा ददाति। एवं भक्तिः दृढ़ा धीयताम् आधीयताम् इति आचार्यः भगवान् शंकराचार्यः अत्र वदति। एतदनन्तरम् अन्यः विषयः आगच्छति, शान्त्यादिः परिचीयताम्। शान्त्यादीनां चयनं करणीयमस्ति। तद्विषये श्वः इत्युक्ते अग्रिमपर्याये वयं चर्चां करिष्यामः। इदानीं 10 निमेषाः सन्ति। केऽपि प्रश्नं प्रष्टुम् इच्छन्ति चेत् प्रष्टुं शक्नुवन्ति। प्रश्नार्थम् अवसरः अस्ति। नमस्ते। नमस्ते। आत्मकृपा इति यदुच्यते भवद्भिः, तद् मुमुक्षत्वम् इति वक्तुं शक्यते वा? न, मुमुक्षुत्वं तु किम् अस्ति? साधनं। वदामि, मुमुक्षुत्वं तु साधनमस्ति। विवेकः, वैराग्यं, समाधि, षट्क संपत्तिः मुमुक्षुत्वं। मुमुक्षुत्वं किमस्ति? मोक्षो मे भूयादिति दृढेच्छा, ये मुमुक्षुत्वम् अस्ति। परन्तु बहवः वदन्ति अहम् ईश्वर साक्षात्कारं कर्तुम् इच्छामि इति वदति, अहम् आत्म साक्षात्कारं कर्तुम् इच्छामि इति बहवः वदन्ति। तस्य अर्थः अस्ति मुमुक्षा अस्ति। आत्म साक्षात्कारः अर्थात् मुमुक्षा एव अस्ति, मोक्ष प्राप्तिरेव अस्ति। आत्म साक्षात्कारः इति कथनं सरलं, परन्तु आत्म साक्षात्कारस्य कार्यं तु मोक्षमेव अस्ति। सः मुक्तः भवति। आत्मानं यदा विजानाति तदा अनात्मानः ये सन्ति तेषां प्रभावः तस्य उपरि न भवति, मुक्तः एव। अत्र आत्मकृपा इत्युक्ते उदाहरणं यथा प्रातः ब्राह्म मुहूर्ते जागरणं कृत्वा ईश्वरचिन्तनं करणीयम्। शिवानंद जी महाराजः तु तावदपि वदन्ति, कदाचित् शीतप्रदेशः अस्ति, बहु शैत्यम् अस्ति, प्रातः उत्थाय स्नानं न शक्यते, चिन्ता मास्तु, स्नानं मास्तु, मुखं प्रक्षालयतु, किंचित् उदरं सर्वं स्वच्छं कृत्वा पादौ प्रक्षाल्य शरीरं किंचित् स्वस्थतया भवतु, उपविशतु, ईश्वर चिन्तनं करोतु। आचार्याः तु तावद् वदन्ति, यदा ईश्वर चिन्तनं करोति तदा हिमालय दिशि मुखं कृत्वा उपविशतु। यस्मिन् भागे, यस्यां दिशि हिमालयः अस्ति, मुखं कृत्वा उपविशतु इति बहवः वदन्ति। किमर्थम् इत्युक्ते हिमालये बहवः योगिनः सन्ति, कति युग युगान्तरात् तत्रैव सन्ति, दृश्याः अदृश्याः, तेषां साधनाः सन्ति। प्रातः काले यदा ब्राह्म मुहूर्ते तस्मिन् समये तेषां मानसिक तरंगानां प्रसारः भवति। तत्र यदि ब्राह्म मुहूर्ते उपविश्य कोऽपि ब्रह्मात्म चिन्तनं करोति, ध्यानं करोति, तेषां तत्तरंग प्राप्तिः भवति। अतः ब्राह्म मुहूर्त कालः उत्तमः। पुनः ब्राह्म मुहूर्त कालः इतोपि बहूनि कारणानि सन्ति। यथा ब्राह्म मुहूर्त कालः तथैव अन्यदपि चिन्तनीयम्। इदानीम् उदाहरणम् आत्मकृपा विषये वदामि। इदानीं ब्राह्म मुहूर्त काले निद्रापि सम्यक् आगच्छति, प्रातः सम्यक् निद्रापि आगच्छति, तदपि सुखमस्ति, महत् सुखमस्ति, प्रत्यक्ष सुखमस्ति, अनुभूयते। अतः निद्रां त्यक्तुम् इच्छा न भवति। निद्रां न त्यजति इत्युक्ते हानिरेव अस्ति। ब्राह्म मुहूर्ते निद्रां त्यक्त्वा उपविशति चेत् लाभः अस्ति, परन्तु सुख प्राप्ति दृष्ट्या सः न उत्तिष्ठति चेत् हानिः अस्ति। अतः तस्य उपरि आत्मनः कृपा न अभवत्। आत्मनः कृपा यदा भवति नैव एतादृशं सुखं नापेक्षितं, महत् सुखं, सुखसागरम् अपेक्षितम् अस्ति। आत्मसाक्षात्कारः प्राप्तव्यः अस्ति। ब्राह्म मुहूर्त्याम् उत्थाय केवलं चिन्तनं करिष्यामि इति अस्ति आत्मकृपा।
अर्थात स्वस्य महती इच्छा तदर्थम एवं मार्गे सदा सर्वदा उदाहरणं यथा कदाचित् कश्चन गुरुः भगवद्गीता उपदेशं करोति उपदेशस्य कालः निश्चितः अस्ति तस्मिन् काले गृहे अतिथयः आगच्छन्ति इदानीं किं करणीयम् अतिथि सेवार्थं तत्र उपविशामश्चेत् प्रवचनं गच्छति प्रवचनं गच्छामः चेत् अतिथि सेवा अपि गच्छति अतः अत्र आत्मकृता कृपा कथं भवेत् तदा आत्मकृपा किं भवति आत्मा अनुकूलतां साधयितुं तानपि बोधयति बहु उत्तम प्रवचनम् अस्ति जीवने बहु लाभः अस्ति मम जीवने तु महत् परिवर्तनम् अस्ति मम स्वभावं तु भवन्तः जानन्ति स्म इदानीन्तन स्वभावमपि भवन्तः जानन्ति किं तत्र किञ्चित् गत्वा उपविशामः एकघण्टायाः विषयः अस्ति कदाचित् ते वदन्ति अस्तु अस्तु उपविशामः अथवा अनन्तरं मिलामः इति कृत्वा गच्छन्ति भवतु उभयमपि आत्मकृपा अस्ति अन्यथा सः एव आत्मा वदति अरे ते आगतवन्तः एतान् त्यक्त्वा गच्छामः चेत् एतेषां मनसि दुःखं भविष्यति एतदस्ति तदस्ति पुनः सा कृपा आत्मकृपा नास्ति तो या कापि परिस्थितिः भवतु सर्वस्यामपि परिस्थितौ अस्माकं मनः योग्यमार्गं यदा न त्यजति तदा मनसः कृपा आत्मकृपा इति उच्यते अतः इति भेदः अस्ति अहं स्वयमपि तस्मिन् मार्गे भवामि तत्र किमपि अल्टर्नेट न स्वीकरोमि कान्फ्लिक्ट् विना इति तत्र अस्तु अस्तु सत्यम् अवगतं धन्यवादः अन्यस्य कस्यापि प्रश्नः कदाचित् गमनसमये सर्वे अपि यदि एकवारं मुखं दर्शयन्ति चेत् मम परिचयः भवति कति जनाः उपविशन्ति इति तदा एव कल्पना आगच्छति के उपविशन्ति अनन्तरं मुखं दृष्ट्वा समाधानमपि प्राप्यते तत् सम्यक् श्रुतवन्तः वा इति संस्कृतेन अस्ति इति कारणात् कदाचित् सर्वेषां कृते अवगन्तुं बहु सारल्यं न स्यात् इति भवितुम् अर्हति अतः यदि कस्यचित् तथा कस्मिन् विषये न अवगतम् इति अस्ति चेत् प्रष्टुं शक्नोति यदा कदापि अथवा तस्मिन् काले अपि मुखं दर्शयित्वा मया नावगतम् इति पृच्छति चेत् अहं वक्तुं शक्नोमि मम विक्षेपः न भवति अतः मनसि तथा न चिन्तयन्तु मम विक्षेपः भविष्यति विषयः बहु गभीरः अस्ति परन्तु विषयः अस्माकं स्वस्य अस्ति अतः स्वस्य विचारः करणीयः अस्ति तदर्थम् एकैकः अंशः यथा अवगच्छेत् मम तु इच्छा अस्ति यदि भवन्तः अनुवर्तनं करिष्यन्ति तर्हि कदाचित् एषः विषयः बहु मुख्यविषयः किञ्चित् विस्तरशः स्वीकृतवान् इतः परं तु एकस्यां कक्षायां बिन्दुद्वयं बिन्दुत्रयं भवति अतः अधिकाधिकं 7-8 कक्षासु सर्वं समाप्तं भविष्यति अग्रे यदि भवतां सर्वेषाम् इच्छा भवति तर्हि वयम् उपनिषदध्ययनम् अथवा किञ्चित् अन्यदध्ययनमपि गहनाध्ययनं कर्तुं शक्नुमः अहं समयं कल्पयिष्यामि समयं दास्यामि पश्यतु एतत् वर्गः इदानीं 10 पर्यन्तम् अभवत् किल तत् सर्वेषां पूर्वतन वर्गाणां लिंक् प्राप्तुम् इच्छन्ति चेत् भवन्तः अत्र भवताम् ईमेल् अड्रेस् स्थापयन्तु
पूर्वतन सर्ववर्गाणामपि लिङ्क् वयं प्रेषयामः। ईमेल लिंक कुत्र स्थापयेत्? चाट् बाक्स् मध्ये स्थापयतु। द्वितीयवारं श्रोतुम् अनुकूलता भविष्यति, संस्कृतस्य अभ्यासाय अपि भवति। सम्यक्। मम तु महान् सन्तोषः अस्ति। मम स्वप्नः आसीत् संस्कृतमाध्यमेन वेदान्तशिक्षणं। सन्यासी जीवनात् पूर्वतः मम स्वप्नः आसीत्। इंग्लिश माध्यमेन, हिंदी माध्यमेन अथवा यथा अस्माकं गुजराती भाषा गुजराती माध्यमेन बहवः आचार्याः वदन्ति संस्कृतेन वक्तव्यमिति मम स्वप्नः आसीत्। तं स्वप्नं भवन्तः सर्वे साकारं कुर्वन्तः सन्ति। कृत्वा महान् सन्तोषः। स्वामिन् पूर्वं मम नाम भोगः, वस्तुतः अटलाण्टा नगरतः अस्मि। सद्यः भारते मम पुत्र्याः विवाहार्थम् आगतवान् अस्मि। तत्र भवान् यदा उक्तवान् एकस्मिन् श्लोके पूर्वं आत्मा स्वयं वृणोति इति, तर्हि अस्माकं हस्ते किमपि नास्ति इति वा? अस्माकं न तथा आत्मा इत्युक्ते आत्मा सत्यं स्वं वृणोति। वदामि। तत्र नायमात्मा प्रवचनेन लभ्यः, न मेधया न बहुना श्रुतेन, यमे वैष वृणुते तेन लभ्यस्। अर्थात अयम आत्मा इति एकः अहम इति भिन्नः इति नास्ति। आत्मा अयम आत्मा एव अहम अस्मि। यदा अहम वदामि तदा अहम इत्युक्ते देहः इंद्रियाणि इति नाहं देहः, नाहम् इंद्रियाणि, नाहं मनः, नाहं बुद्धिः। यथा बहुषु सर्वत्र उच्यते खलु, अहम इंद्रियाणि नास्मि, अहम देहः नास्मि, अहम मनः नास्मि, अहम बुद्धिः नास्मि। ततः परे यः अस्ति सः एव अहम् अस्मि, सः एव आत्मा अस्ति, सः एव अहम् अस्मि। अर्थात अयम आत्मा यस्य वर्णनं करोति इत्युक्ते आत्मकृपा अस्ति खलु, सा आत्मकृपा यस्य अस्ति सः अहम् अस्मि। मम एव कृपा आत्मकृपा अस्ति। अहं मां प्रति यदि जागरूकः अस्मि, प्रमत्तः नास्मि, तर्हि अहम् आत्मनः वर्णनं करोमि। यदि अहं स्वप्रति जागरूकः नास्मि, सावधानः नास्मि, तर्हि अहं स्वप्रति अन्यायं करोमि, अत्याचारं करोमि। अतः अहं स्वात्मानं त्यक्त्वा अन्यं पश्यामि चेत् आत्मनः वर्णनं नास्ति, अन्यस्य वर्णनमस्ति। अतः अन्यस्य स्वीकारः मास्तु, स्वस्य स्वीकारः। यदा अहं स्वस्य कृते स्वस्य स्वीकारं करोमि तदा एव अस्ति आत्मकृपा। अतः एषः आत्मा यदा वर्णनं करोति इत्युक्ते अन्यान् सर्वान् त्यक्त्वा केवलं स्वस्य वर्णनं करोति, स्वयमेव अहमेव इति चिन्तयति, तदा एव सः एतत् प्राप्तुं शक्नोति इत्यर्थः। अदर्वैस् नास्ति। एतस्मिन् अन्य विषयाणां चिन्तनं करोति चेत् आत्मानं त्यक्त्वा एव अन्य विषयाणां चिन्तनं भवति। किञ्चित् गूढः अर्थः अस्ति। यदा कठोपनिषद अध्ययनं भविष्यति तदानीम् इतोपि भाष्यानुसारं किञ्चित् डिटेल् गच्छामः। प्रश्नस्य उत्तरे बहु डिटेल् न भवति, पठनसमये अधिकं भविष्यति, श्रोतुं शक्नुमः। अन्यत् किमपि अस्ति केनापि प्रष्टव्यम्? अद्य बहवः मेसेज् अपि सम्यक् दत्तवन्तः, बहूनाम् अस्ति। उत्तमं, तर्हि इदानीम् अत्र समापयामः। ॐ
पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति।